श्वस्यात्मेश्वरकं शाश्वतम् शिवमच्युतं नारायणं महात्मेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारा यच्च किञ्चिगः सर्वं दृश्यते श्रोयतेऽपि वा अन्तर्बहिश्च तत्सर्वं व्याप्यनारायण स्थितः अनन्तमव्ययं कविकं समुद्रितं विश्वशम्भुवम् पद्मकोशप्रतिकाशकम् हृदयम् चाप्यथो मुखम् अधो निष्ठ्यामितस्याम् तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलम् संततकं विश्वस्यायतनम् महत् सन्ततकम् शिलाभिस्तुलम् भक्त्या तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महारज्ञे विश्वाचार्य विश्वतो मुखा चौद्र भगवे भजन्तिष्ठन्नाहारम जनक्नवी यरिया गोधमदस्याहे रश्मयस्तस्य सन्तदा संतापयति स्वं देहमापागतलमस्तकं तस्य मध्ये वर्तति व्यवस्थितः

राजाधिराजाय प्रसन्न साहिने नमो वयम वै श्रवणाय कुर्महे समे कामान्ता मकामाय मह्यम कामेश्वरो वै वे श्रवणो ददातु कुबेराय वै श्रवणाय महाराजा

ब्रह्माधिपते ब्रह्मनोधिपते ब्रह्मा शिवोमि अस्तु सदा शिवोम ऋतगं सत्यं परं ब्रह्म पुरुषं श्रेष्ठपिङ्गलं उधरेताम् विलोपाक्षं विश्वरूपायै नमो नमः ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुं प्रचोदयात् ओम तत्पुरुषाय विद्महे वहा धीमहि तन्नो रुद्र प्रचोदयात् ओम कास्ययनाय विद्महे कन्या धीमहि तन्नो दुरज्ञ प्रचोदयात् ओम श्री ललिता परमेश्वरी देव्यै नमः वेदोप्य दे सुवर्णमन्द पुष्पम समर्पयामि हितेव देव की शिक्षा

मुवानी में भर दिए अग्नि तंबय लटे होरम लो भर के तुझे नगु चुन श्रीनज राजा सत्य की अग्नि जय मंगल निशुभ मंगल श्रीदेवी श्रित कलवल चित्तुमी तल श्री दलित చుట్టూ కో నాటుని కవేరి నడుమనున్న నాట కొడు శ్రీ మనుర నట రాజమును నటించు శ్రీ మనుర మీ నాటకుడు శ్రీ మను

शुपा मंगलं। मंगलं शुपा शुपा हर ये हर हादे श्रीदेवादेवके श्रितकल्पवल्लिके चित्जुनि तल्लि के श्रीलितकी श्रीदेवादेव के श्रितकल्पवल्लिकी चित्तजुनि तल्लि के की, की नारी शिरोमणिके की। मम्मेलु मेलु नारी शिरोमणिके नवपद्मपाणिके नवपद्मपाणिकी मम मेलु श्रीमधुर मीनाक्षिकी जयमङ्गलं नित्यशुभ जय मङ्गलं नित्यशुभमङ्गलम् जयमङ्गलं नित्यशुभमङ्गलम्